जय श्री शनिदेव भगवान की। भक्तों, में आज आपको शनिदेव का एक रहस्य बताने जा रहा हूँ, जिसे सुनकर आपके जीवन में धन की राहें खुद खुलने लगेगी। कहा जाता है जिस पर शनिदेव की कृपा पड़ जाए। भक्तों, शनिदेव कर्मों के देवता है, पर जब ये प्रसन्न होते हैं तो जीवन में ऐसी उन्नति देते हैं कि बंद किस्मत भी एक झटके में चमक उठती है। अगर किसी को लगता है कि पैसा आकर टिकता नहीं, कमाते हैं पर घर नहीं बसता, मेहनत ज्यादा है परिणाम कम, तो बस आज यह शनिदेव का चमत्कारी मंत्र श्रवण कर लो। कहते हैं कि शनिदेव की कृपा से धन सिर्फ आता ही नहीं, रुकता भी है। व्यापार में अटकी हुई डीले अचानक से पूरी हो जाती हैं और नौकरी में तकदीर और सम्मान दोनों बढ़ते हैं और घर में बरकत ऐसी होती है जैसे सुख स्मृति की नदियां बहने लगी है। तो आइए भक्तों, ध्यान और श्रद्धा पूर्वक शनिदेव का मंत्र का श्रवण करते हैं। ओम नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जना समाभासं रविपुत्रं यमराग्रजं छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनासमाभासं रविपुत्रं यमराग्रजम् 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 छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनासमाभासं रविपुत्रं यमराग्रजम्। छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनासमाभासं रविपुत्रं यमराग्रजम् छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्।